महाकाल शनि मृत्युंजय स्तोत्रम् अथ ध्यानम्। नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गे त्रिदण्डे शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिर्जयत्यशेषासुरनाशकारी मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवम् प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धितम्। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्ति प्रभेदस्य महाकालस्य साम्प्रतं शनैर्मृत्युञ्जय स्तोत्रम् ब्रूहि मे नेत्रजन्मनः अकालमृत्युहरणम् अयमृत्युनिवारणम् शनिमन्त्रप्रभेदाये तरयुक्तं यत्स्तवं शुभम् गतीनां चतुर्थ्यन्तं नमोऽन्तं मनुनायुतम्। ईश्वर प्रियतमे गौरी सर्वलोकहिते रते गृह्यात् गृह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जय स्तोत्रं प्रवक्ष्यामि तवाधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकरणं आयुवृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीय प्रयत्नतः गोपितं सर्वतन्त्रेषु तच्छृणुष्व महेश्वरी। ॐ अस्य श्री महाकाल शनिमृत्युञ्जय स्तोत्रमन्त्रस्य पिप्पलाद ऋषिरनुष्टुप् महाकाल शनिर्देवता शं बीजमायसी शक्तिः कालपुरुषायेति कीलकम् महाकालापमृत्युनिवारणार्थे पाठे विनियोगः। न्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्ध्निविन्यस्य
न्यस्य मुखे वैवस्वतं न्यसे गले तु विन्यसेन्बन्धं वान्भोर्महाग्रहं न्यसे हृदि न्यसेन्महाकालं गुह्ये कृशतनुं न्यसे जान्वोस्तूडुच्चरं न्यस्त पादयोस्तु शनैश्चरम् एवं न्यासविधिं कृत्वा पश्चात्कालात्मनः शने न्यासं ध्यानं प्रवक्ष्यामि तनौ ध्यात्वा पठेन्नरः कल्पादियुतभेदाश्च कराङ्गव्यासरपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते मन्त्रन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रभवाद्यब्दां शीर्षे कालजिते नमः नित्यसेव्याय विन्यसेदयने भुवोः सौरये च नमस्तेस्तु दण्डयोर्विन्यसेद्यतुं श्रावणं भावये दर्ष्णो नमः कृष्णनिभाय च महोग्राय नमो भाद्रं तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्ष्याय चाश्विनं विन्यसेन्मुखे नमो नीलमयूर्वाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्ष न्यसेत् बाहवो महारुद्राय पे नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वै चोदरे न्यसेत् मन्दगाय नमो मेढे न्यसेत् वै फाल्गुनं तथा भुवोर्न्यसेत् चैत्रमासं नमः शिवो भवाय च वैशाखं विन्यसेञ्जान्वो नमः सर्वतकाय च जङ्घ्यो भवियेज्येष्ठं भैरवाय नमस्तथा आषाढं पादयोश्चैव शयने च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च न्यसेन्मूलं पादयोश्च ग्रहाय शनये नमः नमः सर्वजिते चैव तोयं सर्वाङ्गलौ न्यसेत् न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च विष्णुभं भावये जङ्घो भये शिष्टतराय च जानुद्वये धनिष्ठां च न्यसेत् कृष्णरुचे नमः उरुद्वये
द्वये वरुर्णक्षं न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेन्द्रे जटाजूटधराय च पृष्ठे उत्तरभाद्रं च करालाय नमस्तथा रेवती च न्यसेन्नाभौ नमो मन्दचराय च गर्भदेशे न्यसेद्धस्थं नमः श्यामतराय च नमो भोगिस्यजे नित्यं यमं स्तनयुगे न्यसेत् कृत्तिकां हृदये नमस्तैलप्रियाय च रोहिणीं भावये हस्ते नमस्ते खड्गधारिणे निगम्यसेत् वामहस्ते त्रिदण्डोल्लसिताय च दक्षार्धे भावये रौद्रं नमो वै प्राणधारिणे पुनर्वसो मर्धवामे नमो वै चापधारिणे दिश्यं न्यसेत् दक्षबाहौ नमस्ते हरमन्यवे सार्पं न्यसेत् वामबाहौ जोग्रचापायते नमः मघां विभावयेतु कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेत् भगीर्क्ष च नमः क्रूरग्रहाय च भावयेत् दक्षनासायम् अर्यमाणं च योगिने भावयेत् वामनासायारस्तर्क्षधारिणे नमः वाष्टं न्यसेत् दक्षकर्णे कृशरान्नप्रियाय च स्वाति न्यसेत् वामकर्णे नमो ब्रह्मयाय च विशावखां च दक्षनेत्रे नमस्ते ज्ञानद्रष्टये विष्कम्भं भावयेत् शीर्षे सङ्घौकाराय ते नमः सन्धौ महामन्दर नमोऽस्तु ते नेत्रयोः सन्धवायुष्म योगं भीष्माय ते नमः सौभाग्यं भावयेन्नासा सन्धौ फलाशनाय च शोभनं भावयेत् कर्णं सन्धौ पुण्यात्मने नमः नमः कृष्णायातिगण्डम् अनुसन्धौ विभावयेत् नमो निर्मांसदेहाय सुकर्माणं शिरोधरे धृतिं न्यसेत् दक्षबाहौ पृष्ठे छायासुताय च तन्मूलसन्धौ शूलं च न्यसेत् दुग्रायते नमः यत्कर्पूरे न्यसेत् गण्डं नित्यानन्दाय ते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत् ध्रुवं तदङ्गलीमूलं सन्धौ कृष्णाय ते नमः व्याघातं भावयेत् बाहौ बाहुपृष्ठकृशाय च हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः तत्पूर्परे न्यसेत् वज्रं सानन्दाय नमोऽस्तु ते सिद्धि तन्मणिबन्धे च
न्यसेत्कालाग्नेय नमः व्यतिपातकराग्रेषु न्यसेत्कालकृते नमः व्रीर्यांसदक्षपार्श्व सन्धौ कलात्मने नमः परिघं भावयेद्वाम पार्श्वसन्धौ नमोऽस्तु ते न्यसेद्दक्षोरुसन्धौ च शिवं वैकालसाक्षिणी तज्जानौ भावयेत् सिद्धिं महादेहाय ते नमः साध्यं न्यसेच्च तदगुल्फ सन्धौ धीराय ते नमः न्यसेत्तदङ्गुलीसन्धौ शुभं रौद्राय ते नमः न्यसेद्वामारुसन्धौ च शुक्लं कालभिदे नमः ब्रह्मयोगं च तज्जानौ न्यसेत्सद्योगिने नमः इन्द्रं तद्गुल्फसन्धौ च योगाधीशाय ते नमः न्यसेत्तदङ्गलीसन्धौ नमो भव्याय वैधृतम् तव करणं भावयेद्यज्वने नमः बालवं भावयेद्रक्ते संहारक नमोऽस्तु ते कौलवं भावयेद्दस्थिं नमस्ते सर्वभक्षिणे तैतिलं भावयेन्मासे आममासप्रियाय च करं न्यसेद्वपायां च सर्वग्रासाय ते नमः न्यसेद्वणिजं मज्जायां सर्वान्तक नमोऽस्तु ते वीर्ये विभावयेद्वेष्टिं नमो मन्युगतेजसे रुद्रमित्रपितृवसुवान्येतांश्च पञ्च च मुहूर्ताश्च दक्षपादनर हवेषु भावयेन्नमः खगेशाय च स्वस्थाय खेचराय स्वरूपिणे पुरुहूतशतमुखे विश्व वेदो विधुंस्तथा मुहूर्ताश्च वामपाद नखेषु भावयेन्नमः सत्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते वह्निनक्तं चरांश्चैव वरुणार्यमयोनिकान् मुहूर्ताश्च दक्षहस्त स्तनेषु भावयेन्नमः लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामद्रष्टये वामनहस्तनखिण्वन्त्य वर्णेशाय नमोऽस्तु ते गिरिशायाहिर्बुधन्यपूषा जपाददस्त्रांश्च भावये राशिभागे राशिगाय
राशि भ्रमणकारिणे राशिनाथाय राशिनां फलदात्रे नमोऽस्तु ते यमाग्नि चन्द्रादितिक विधातांश्च विभावये ऊर्ध्वहस्तदक्षनखे वन्त्यकालाय ते नमः तुलोच्चस्थाय सौम्याय नक्रुपूर्भम्रहाय च समिरत्वश्च जीवांश्च विषेणुतिग्मद्रथिन्यसे ऊर्ध्ववामहस्तनखेष्व अन्यग्रह निवारिणे तुन्ताय च वरिष्ठाय नमो राहु सखाय च रविवारं ललोट च न्यसेद्धीमदृशे नमः सोमवारं न्यसेत् स्वान्त्ये नमो ब्रह्मस्वरूपिणे मेत्रे न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वावे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मासाय नमोऽस्तु ते घटिकां न्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन् नमस्तेस्तु सर्वपापप्रणाशक त्रिपुरस्य वधार्थाय शम्भुजताय ते नमः नमः कालशरीराय कालनुन्नाय ते नमः कालहेतु नमस्तुभ्यं कलनन्दाय वै नमः अखण्डदण्डमानाय वानाद्यन्ताय वै नमः कालदेवाय किलाय कालकालाय ते नमः महाकल्पं कालरूपं च भैरव मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दाचारं सव अभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् हर्तारं ग्रहजातानां कलानामधकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् सर्वेषामेव भूतानां सुखदं शान्तभव्यं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालं मृत्युहरणम् अयमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालरूपेण संसारं भक्षयन्तं महाग्रहं
च सर्वग्रह निवारणम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगाः सर्वे न कालः कस्यचित् वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालादेव जगत् सर्वं काल एव बलीयते कालरूपः स्वयं शम्भुर्कालात्मा ग्रहदेवता चण्डीशो रुद्रडाकिन्या क्रान्तश्चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीशः शुक्रसंयुक्तो जिह्वया ललितः पुनः शतजस्तामसि शोभी स्थिरात्मा विद्यतायुतः तुष्टिकरः शिवे अद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठेत् शृणुयात्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्योर्भयं नैव शतवर्षावधि प्रिये ज्वराः सर्वे विनश्यन्ति शत्रुविस्फोटकच्छुकाः त्रिवासौरी स्मरेद्रात्रौ महाकालं यजन् पठेत् जन्मक्षैर्च यदा सौर्मी वेदेतत् सहस्रकम् वेदगे वामवेदे वाजिपैदर्धसहस्रकम् द्वितीय द्वादशे मन्दे ततो वाचाष्टमेऽपि वा तद्राशौ तु भवेद्यावत् पठेत् तावद्दिनावधि चतुर्थये दशमये वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च गुरुलाघव ज्ञानेन पठेदावृत्ति संख्यया शतमेकत्रयं नाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयो भवेत् महाकालालये पीठे हेयथवा जलसन्निधौ पुण्यक्षेत्रेष्वत्थमूले तैलकुम्भाग्रतो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहम् परस्वस्त्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधम् कालक्रमेण कथितं न्यासक्रमं समन्वितं प्रातः काले शुचि भूत्वा पूजयां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघसर्पादितो भयं नाग्नितो न जलाद्वायोर्देशदेशान्तरेऽथवा नाकाले मरणं
तेषां नापमृत्युभयं भवेत्। आयुर्वर्षशतसाग्रं भवन्ति चिरजीविना, नातः परतरं स्तोत्रं शनितुष्टिकरं महत्। शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं, तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं। कथनीयं महादेवी नैभक्तस्य कस्यचित्। आशीर्वादः गावीशपत्रो नगजार्तिहारी, कुमारतातः शशिखण्डधारी। लङ्केशसम्पूजितपादपद्मः पायादनादिः परमेश्वरो नः। ॐ